श्लीं क्लीं सायिनाथाय नमः। लक्ष्मीनारायणाय नमः। श्रीकृष्णराममारुत्यादिरूपाय नमः। शेषसायिने नमः। गोदावरीतटशिरिडिवासिने नमः। भक्तहृदयालयाय नमः। सर्वहृद्वासिने नमः। भूतवासाय नमः। भूतभविष्यद्भाववर्जिताय नमः। कालातीताय नमः। कालाय नमः। कालकालाय नमः। कन्दर्पदमनाय नमः। मृत्युञ्जयाय नमः। अमर्त्याय नमः। मार्त्याभयप्रदाय नमः। जीवधाराय नमः। सर्वधाराय नमः। भक्तवनसमर्थाय नमः। भक्तावनप्रतिज्ञाय नमः। अन्नवस्त्रदाय नमः। आरोग्यक्षेमदायाय नमः। धनमाङ्गल्यदाय नमः। बुद्धिसिद्धिदाय नमः। पुत्रमित्रकलत्रबन्धुदाय नमः। योगक्षेमवहाय नमः। आपद्बान्धवाय नमः। मार्गबन्धवे नमः। भुक्तिमुक्तिस्वर्गापवर्गदाय नमः। प्रियाय नमः। प्रीतिवर्धनाय नमः। अन्तर्यामिने नमः। सच्चिदात्मने नमः। आनन्ददायायै नमः। आनन्दाय नमः। परमेश्वराय नमः। परब्रह्मणे नमः। परमात्मने नमः। ज्ञानस्वरूपिणे नमः। जगतः पित्रे नमः। भक्तानां मातृदातृपितामहायै नमः। भक्ताभयप्रदाय नमः। भक्तपराधीनाय नमः। भक्तानुग्रहकातराय नमः। शरणागतवत्सलाय नमः। भक्तिशक्तिप्रदाय नमः। ज्ञानवैराग्यदाय नमः। प्रेमप्रदाय नमः। संशयहृदयदौर्बल्याय नमः। पापकर्मवापवाक्षयकराय नमः। हृदयग्रन्थिभेदकाय नमः। कर्मविध्वंसिने नमः। शुद्धसत्त्वस्थिताय नमः। गुणातीतगुणात्मने नमः। अनन्तकल्याणगुणाय नमः। अमितपराक्रमाय नमः। जयिने नमः। दुर्धराक्षोभ्याय नमः। अपराजिताय नमः। त्रिलोकेषु अविघातगतये नमः। असख्यरहिताय नमः। सर्वशक्तिमूर्तये नमः। सुररूपसुन्दराय नमः। सुलोचनाय नमः। बहुरूपविश्वमूर्तये नमः। आरूपाव्यक्ताय नमः। चिन्त्याय नमः। सूक्ष्माय नमः। सर्वान्तर्यामिने नमः। मनोवागतीताय नमः। प्रेममूर्तये नमः। सुलभदुर्लभाय नमः। असहाय सहायाय नमः। अनाथनाददीनबन्धवे नमः। सर्वभारभृते नमः। आकर्मानेककर्मानुकर्मिणे नमः। पुण्यश्रवणकीर्तनाय नमः। तीर्थाय नमः। वासुदेवाय नमः। पताङ्गतये नमः। सत्परायणाय नमः। लोकनाथाय नमः। पावनाननघाय नमः। अमृतांशवे नमः। भास्करप्रभाय नमः। ब्रह्मचर्यतपश्चर्यादिसुवत्राय नमः। सत्यधर्मपरायणाय नमः। सिद्धेश्वराय नमः। सिद्धसङ्कल्पाय नमः। योगीश्वराय नमः। भगवते नमः। भक्तवत्सलाय नमः। सत्पुरुषाय नमः। पुरुषोत्तमाय नमः। सत्यतत्त्वबोधकाय नमः। कामादिषड्वैरिध्वंसिने नमः। अभेदानन्दानुभवप्रदाय नमः। सर्वमतसम्मताय नमः। दक्षिणामूर्तये नमः। श्रीवेङ्कटेशरमणाय नमः। अद्भुतानन्तचर्याय नमः। प्रपन्नार्तिहराय नमः। संसारसर्वदुःखक्षयकराय नमः। सर्ववित्सर्वतोमुखाय नमः। सर्वान्तर्बहिस्थिताय नमः। सर्वमङ्गलकराय नमः। सर्वभीष्टप्रदाय नमः। समरससन्मार्गस्थापनाय नमः। श्रीसमर्थसद्गुरु साईनाथाय नमः। ॐ ऐं ह्रीं श्लीं क्लीं साईनाथाय नमः। लक्ष्मीनारायणाय नमः। श्रीकृष्णराममारुत्यादिरूपाय नमः। शेषसायिने नमः। गोदावरीतटशिरिडिवासिने नमः। भक्तहृदयालयाय नमः। सर्वहृद्वासिने नमः। भूतवासाय नमः। भूतभविष्यद्भाववर्जिताय नमः। कालातीताय नमः। कालाय नमः। कालकालाय नमः। कन्दर्पदमनाय नमः। मृत्युञ्जयाय नमः। अमर्त्याय नमः। मार्त्याभयप्रदाय नमः। जीवधाराय नमः। सर्वधाराय नमः। भक्तवनसमर्थाय नमः। भक्तावनप्रतिज्ञाय नमः। अन्नवस्त्रदाय नमः। आरोग्यक्षेमदायाय नमः। धनमाङ्गल्यदाय नमः। बुद्धिसिद्धिदाय नमः। पुत्रमित्रकलत्रबन्धुदाय नमः। योगक्षेमवहाय नमः। आपद्बान्धवाय नमः। मार्गबन्धवे नमः। भुक्तिमुक्तिस्वर्गापवर्गदाय नमः। प्रियाय नमः। प्रीतिवर्धनाय नमः। अन्तर्यामिने नमः। सच्चिदात्मने नमः। आनन्ददायायै नमः। आनन्दाय नमः। परमेश्वराय नमः। परब्रह्मणे नमः। परमात्मने नमः। ज्ञानस्वरूपिणे नमः। जगतः पित्रे नमः। भक्तानां मातृदातृपितामहायै नमः। भक्ताभयप्रदाय नमः। भक्तपराधीनाय नमः। भक्तानुग्रहकातराय नमः। शरणागतवत्सलाय नमः। भक्तिशक्तिप्रदाय नमः। ज्ञानवैराग्यदाय नमः। प्रेमप्रदाय नमः। संशयहृदयदौर्बल्याय नमः। पापकर्मवापवाक्षयकराय नमः। हृदयग्रन्थिभेदकाय नमः। कर्मविध्वंसिने नमः। शुद्धसत्त्वस्थिताय नमः। गुणातीतगुणात्मने नमः। अनन्तकल्याणगुणाय नमः। अमितपराक्रमाय नमः। जयिने नमः। दुर्धराक्षोभ्याय नमः। अपराजिताय नमः। त्रिलोकेषु अविघातगतये नमः। असख्यरहिताय नमः। सर्वशक्तिमूर्तये नमः। सुररूपसुन्दराय नमः। सुलोचनाय नमः। बहुरूपविश्वमूर्तये नमः। आरूपाव्यक्ताय नमः। चिन्त्याय नमः। सूक्ष्माय नमः। सर्वान्तर्यामिने नमः। मनोवागतीताय नमः। प्रेममूर्तये नमः। सुलभदुर्लभाय नमः। असहाय सहायाय नमः। अनाथनाददीनबन्धवे नमः। सर्वभारभृते नमः। आकर्मानेककर्मानुकर्मिणे नमः। पुण्यश्रवणकीर्तनाय नमः। तीर्थाय नमः। वासुदेवाय नमः। पताङ्गतये नमः। सत्परायणाय नमः। लोकनाथाय नमः। पावनाननघाय नमः। अमृतांशवे नमः। भास्करप्रभाय नमः। ब्रह्मचर्यतपश्चर्यादिसुवत्राय नमः। सत्यधर्मपरायणाय नमः। सिद्धेश्वराय नमः। सिद्धसङ्कल्पाय नमः। योगीश्वराय नमः। भगवते नमः। भक्तवत्सलाय नमः। सत्पुरुषाय नमः। पुरुषोत्तमाय नमः। सत्यतत्त्वबोधकाय नमः। कामादिषड्वैरिध्वंसिने नमः। अभेदानन्दानुभवप्रदाय नमः। सर्वमतसम्मताय नमः। दक्षिणामूर्तये नमः। श्रीवेङ्कटेशरमणाय नमः। अद्भुतानन्तचर्याय नमः। प्रपन्नार्तिहराय नमः। संसारसर्वदुःखक्षयकराय नमः। सर्ववित्सर्वतोमुखाय नमः। सर्वान्तर्बहिस्थिताय नमः। सर्वमङ्गलकराय नमः। सर्वभीष्टप्रदाय नमः। समरससन्मार्गस्थापनाय नमः। श्रीसमर्थसद्गुरु साईनाथाय नमः। ॐ ऐं ह्रीं श्लीं क्लीं सा। साईनाथाय नमः। लक्ष्मीनारायणाय नमः। श्रीकृष्णराममारुत्यादिरूपाय नमः। शेषसायिने नमः। गोदावरीतटशिरिडिवासिने नमः। भक्तहृदयालयाय नमः। सर्वहृद्वासिने नमः। भूतवासाय नमः। भूतभविष्यद्भाववर्जिताय नमः। कालातीताय नमः। कालाय नमः। कालकालाय नमः। कन्दर्पदमनाय नमः। मृत्युञ्जयाय नमः। अमर्त्याय नमः। मार्त्याभयप्रदाय नमः। जीवधाराय नमः। सर्वधाराय नमः। भक्तवनसमर्थाय नमः। भक्तावनप्रतिज्ञाय नमः। अन्नवस्त्रदाय नमः। आरोग्यक्षेमदायाय नमः। धनमाङ्गल्यदाय नमः। बुद्धिसिद्धिदाय नमः। पुत्रमित्रकलत्रबन्धुदाय नमः। योगक्षेमवहाय नमः। आपद्बान्धवाय नमः। मार्गबन्धवे नमः। भुक्तिमुक्तिस्वर्गापवर्गदाय नमः। प्रियाय नमः। प्रीतिवर्धनाय नमः। अन्तर्यामिने नमः। सच्चिदात्मने नमः। आनन्ददायायै नमः। आनन्दाय नमः। परमेश्वराय नमः। परब्रह्मणे नमः। परमात्मने नमः। ज्ञानस्वरूपिणे नमः। जगतः पित्रे नमः। भक्तानां मातृदातृपितामहायै नमः। भक्ताभयप्रदाय नमः। भक्तपराधीनाय नमः। भक्तानुग्रहकातराय नमः। शरणागतवत्सलाय नमः। भक्तिशक्तिप्रदाय नमः। ज्ञानवैराग्यदाय नमः। प्रेमप्रदाय नमः। संशयहृदयदौर्बल्याय नमः। पापकर्मवापवाक्षयकराय नमः। हृदयग्रन्थिभेदकाय नमः। कर्मविध्वंसिने नमः। शुद्धसत्त्वस्थिताय नमः। गुणातीतगुणात्मने नमः। अनन्तकल्याणगुणाय नमः। अमितपराक्रमाय नमः। जयिने नमः। दुर्धराक्षोभ्याय नमः। अपराजिताय नमः। त्रिलोकेषु अविघातगतये नमः। असख्यरहिताय नमः। सर्वशक्तिमूर्तये नमः। सुररूपसुन्दराय नमः। सुलोचनाय नमः। बहुरूपविश्वमूर्तये नमः। आरूपाव्यक्ताय नमः। चिन्त्याय नमः। सूक्ष्माय नमः। सर्वान्तर्यामिने नमः। मनोवागतीताय नमः। प्रेममूर्तये नमः। सुलभदुर्लभाय नमः। असहाय सहायाय नमः। अनाथनाददीनबन्धवे नमः। सर्वभारभृते नमः। आकर्मानेककर्मानुकर्मिणे नमः। पुण्यश्रवणकीर्तनाय नमः। तीर्थाय नमः। वासुदेवाय नमः। पताङ्गतये नमः। सत्परायणाय नमः। लोकनाथाय नमः। पावनाननघाय नमः। अमृतांशवे नमः। भास्करप्रभाय नमः। ब्रह्मचर्यतपश्चर्यादिसुवत्राय नमः। सत्यधर्मपरायणाय नमः। सिद्धेश्वराय नमः। सिद्धसङ्कल्पाय नमः। योगीश्वराय नमः। भगवते नमः। भक्तवत्सलाय नमः। सत्पुरुषाय नमः। पुरुषोत्तमाय नमः। सत्यतत्त्वबोधकाय नमः। कामादिषड्वैरिध्वंसिने नमः। अभेदानन्दानुभवप्रदाय नमः। सर्वमतसम्मताय नमः। दक्षिणामूर्तये नमः। श्रीवेङ्कटेशरमणाय नमः। अद्भुतानन्तचर्याय नमः। प्रपन्नार्तिहराय नमः। संसारसर्वदुःखक्षयकराय नमः। सर्ववित्सर्वतोमुखाय नमः। सर्वान्तर्बहिस्थिताय नमः। सर्वमङ्गलकराय नमः। सर्वभीष्टप्रदाय नमः। समरससन्मार्गस्थापनाय नमः। श्रीसमर्थसद्गुरु साईनाथाय नमः।